इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। भारत भूटान देशौ जलवायु परिवर्तन गुणवत्ता वन वन्य जीवन प्रबंधन पर्यावरण क्षेत्राणां क्षमता निर्माण क्षेत्रेषु संयुक्त रूपेण कार्यं कर्तुं सहमतौ अभवताम्। सर्वोच्च न्यायालयेन अद्य दिल्ल्याः मुख्यमन्त्रिणे आम आदमी पार्टीति दलस्य राष्ट्रिय संयोजकाय श्री अरविंद केजरीवालाय मद्यनीति प्रवञ्चनायाः धनशोधन प्रकरणे अल्पावधिक मुक्ति याचिका प्रदत्ता। नेपालदेशे चितवन इक्षकामना जनपदस्य सिमलताल क्षेत्रे त्रिशूली नद्यां बसयानद्वयस्य प्रवाहेण अद्य न्यूनातिन्यूनं 60 यात्रिणः समेत्य भारतीयाः 7 विलुप्ताः सञ्जाताः। भारतीय स्टॉक आपणानि अद्य शिखरस्तरं प्राप्तवन्ति। अपि च विमल्डन टेनिस प्रतियोगितायां जैस्मिन पाओलिनी लंडन नगरे महिलानां एकल क्रीडायाः अन्तिमं चक्रं प्राप्तवती। अथ वार्ताः विस्तरेण। भारत भूटान देशौ जलवायु परिवर्तन वायु गुणवत्ता वन वन्य जीव प्रबंधन पर्यावरण क्षेत्राणां क्षमता निर्माण क्षेत्रेषु संयुक्त रूपेण कार्यं कर्तुं सहमतौ अभवताम्। भूटान देशस्य ऊर्जा प्राकृतिक संसाधन मन्त्रिणः जेम्स शेरिंग इत्यस्य नेतृत्वे एकं प्रतिनिधिदलं नवदेहली नगरे केन्द्रीय पर्यावरण वन जलवायु परिवर्तन राज्यमन्त्रिणं कार्ति वर्धन सिंहं मिलितवन्। उभौ नेतारौ वायु गुणवत्ता जलवायु परिवर्तनं वनानि प्राकृतिक संसाधनानि वन्यजीवाः पुनर्नवीकरणीय ऊर्जा इत्यादीनां विषयेषु चर्चां कृतवन्तौ। भारतस्य वैश्विक उपक्रमस्य अन्ताराष्ट्रिय बिग क्याट अलायंस इत्यस्मिन् सम्मेलने भूटान देशस्य मन्त्रिणे श्री सिंघु धन्यवादं प्रदत्तवान्। सः अवदत् यत् द्वयोः देशयोः भूगोलः पर्यावरण व्यवस्था लोकतन्त्रस्य समानमूल्यानि च समानानि सन्तीति। सः इतोपि अवदत् यत् जलवायु परिवर्तनम् उभयदेशयोः सामान्यचिन्तायाः विषयः वर्तते। श्री शेरिंग इत्यनेन सूचितं यत् भूटान देशः पूर्वमेव कार्बन ऋणात्मकः देशः अस्ति। अपि च स्वस्य ऊर्जायाः प्रमुखं भागं जलविद्युद्द्वारा प्राप्नोति। सर्वोच्च न्यायालयेन अद्य दिल्ल्याः मुख्यमन्त्रिणे आम आदमी पार्टीति दलस्य राष्ट्रिय संयोजकाय श्री अरविंद केजरीवालाय मद्यनीति प्रवञ्चनायाः धनशोधन प्रकरणे अल्पावधिक मुक्ति याचिका प्रदत्ता। न्यायाधीशयोः संजीव खन्ना दीपांकर दत्ता इत्यनयोः एकेन खण्डपीठेन प्रवर्तन निदेशालयद्वारा निगडनं विरुध्य दिल्ल्याः मुख्यमन्त्रिणः याचिका उच्चखण्डपीठाय सम्प्रेषिता। अधुना श्री केजरीवालः न्यायिक कारावासे एव स्थास्यति, यतोहि केन्द्रीयान्वेषणाभिकरणेन मद्यनीति प्रकरणे भ्रष्टाचार निरोधक विधेः अन्तर्गतं श्री केजरीवालः जूनमासस्य 25 दिनाङ्के निगडितः आसीत्। अवधेयं वर्तते यत् प्रवर्तन निदेशालयेन मार्च मासस्य 21 दिनाङ्के केजरीवालः निगडितः। आवास नागरीय कार्यमन्त्री मनोहर लालः केन्द्रीय लोक निर्माण विभागस्य परियोजनाः गुणवत्तायुताः ससमयं पूरयितुं च प्रोक्तवानिति। नवदिल्ल्यां 77-100तमे केन्द्रीय लोक निर्माण विभागस्य वार्षिक दिवसावसरे एकं समारोहम् असौ सम्बोधयन्नासीत्। परियोजनासु इतोपि पारदर्शिताम् आनेतुम् अपि च अल्पमूल्यस्य आवश्यकतासु अपि सः प्रबलं दत्तवानिति। भारतीय जनता पार्टीति दलेन अद्य दिल्ली प्रशासनद्वारा नगरे विद्युत मूल्य संवर्धनम् अभिलक्ष्य राष्ट्रिय राजधान्यां प्रदर्शनं कृतम्। दलनेतारः कार्यकर्तारश्च अस्य नगरस्य ITO इत्याख्ये मार्गे प्रदर्शनं कृतवन्तः। विद्युत वितरणोद्यमैः विद्युत क्रयण समायोजन शुल्कं 6% 7.5%तः 8.75% यावत् संशोधितम् अस्ति। नेपालदेशे चितवन इक्षाकामना जनपदस्य सिमलताल क्षेत्रे त्रिशूली नद्यां बसयानद्वयस्य प्रवाहेण अद्य न्यूनातिन्यूनं 60 यात्रिणः तत्र 7 भारतीयाश्च विलुप्ताः सञ्जाताः। चितवन जनपदस्य नारायण घाट मुलिंग मार्ग खण्डेन सह सिमलताल क्षेत्रे भूस्खलनेन अद्य प्रातः यात्रिभिः सम्भरितं बसयानद्वयं त्रिशूली नद्यां निमज्जितम्। बसयानयोः आहत्य 65 यात्रिणः आरूढाः
आसन्। चितवन जनपदस्य मुख्य जनपदाधिकारी इन्द्रदेव यादवः पुष्टिं कृतवान् यत् अद्य प्रातः 3:30 नद्याम् एतस्मिन् याने निमज्जिते। नेपाल सशस्त्र आरक्षि बलस्य आपत् प्रबन्धनं प्रशिक्षित श्रमशक्तिना सह साहाय्योद्धार अभियानं प्रचालयतीति। उद्धारकर्मिणश्च भूस्खलन मार्गम् उचितं कुर्वन्तीति। संस्कृत वार्तायाः संस्करणम् इदम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलधुरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। अद्य भारतीय स्टॉक आपणानि शिखरस्तरं प्राप्तवन्ति। बीएसई सेंसेक्स 600 अंकानां वृद्धिं कृत्वा 0.78% इति उपरिस्तरे दिनस्य व्यापारं समाप्तीकृतवान्। तत्रैव निफ्टी अपि 0.77% वर्धितस्तरे दिनावसानं कृतवत्। दिल्ली विश्वविद्यालयेन मनुस्मृतेः LLB पाठ्यक्रमे समावेशस्य प्रस्तावः निरस्तीकृतः। नवदिल्ली नगरे वार्ताहरैः सह वार्तालापं कुर्वन् शिक्षामन्त्री श्रीधर्मेन्द्र प्रधानः स्पष्टीकृतवान् यत् विश्वविद्यालयस्य शैक्षणिक परिषदि एतादृशस्य कस्यापि प्रस्तावस्य चर्चा नासीत्। सः अवदत् यत् दिल्ली विश्वविद्यालयस्य कुलपतिना योगेश सिंहेन सह अस्मिन् विषये यदा चर्चा जाता तेन पूर्णतया अस्याः सूचनायाः खण्डनं कृतमिति। नीट परीक्षापत्र प्रवञ्चना संदर्भे सीबीआई इति द्वारा 4 जनाः पटना बेउर कारागारं प्रति प्रेषिताः। प्रश्नपत्राणां प्रवञ्चना प्रकरणे ओएसिस विद्यालयस्य प्राचार्येण अहसानुल हकेन उपप्रधानाध्यापकेन इम्तियाजेन सहिताः 4 जनाः कारागारं प्रति प्रेषिताः। प्राचार्यः हजारीबागस्य विद्यालयानां समन्वयकः आसीत्। उपप्रधानाध्यापकः ओएसिस विद्यालयस्य केन्द्राधीक्षकश्च आसीत्। अन्वेषणकाले ज्ञातं यत् पटना नगरस्य खेमनीचक क्रीडा विद्यालयात् प्राप्तम् आंशिकरूपेण दग्धं प्रश्नपत्रं राष्ट्रिय परीक्षण संस्थायाः NTA इत्यनेन प्राप्तेन प्रश्नपत्रेण सह मेलनं करोति इति। तस्य प्रश्नपत्रस्य श्रृङ्खला परीक्षाकेन्द्रं प्रति हजारीबागस्य कल्लू चौक इत्यस्मिन् ओएसिस विद्यालये आसीत्। केन्द्रीय सशस्त्र आरक्षि बलेषु पूर्व अग्निवीरेभ्यः 10% आरक्षणं प्रदास्यते। केन्द्रीय सैनिक बलानि पूर्वाग्निवीराणां कृते 10% आरक्षणस्य घोषणां कृतवन्तः। अग्निपथयोजनायाः विषये महच्चर्चायाः मध्ये केन्द्रीय सैनिकाः पूर्वाग्निवीराणां कृते 10% आरक्षणं कार्यान्वितं करिष्यन्ति इति समुद्घोषितवन्तः। सीमा सुरक्षाबलं, केन्द्रीय आरक्षित पुलिस बलं, केन्द्रीय औद्योगिक सुरक्षाबलं, सशस्त्र सीमाबलम् इत्यादिषु अग्निवीरेभ्यः वयोनियमेषु अपि शैथिल्यं प्रदास्यते। तेन सममेव 10% आरक्षणमपि प्रदास्यते। तेषां शारीरिक दक्षता परीक्षापि न भविष्यति। CISF इत्यस्य महानिदेशिकया नीना सिंह इत्यनया उक्तं यत् गृहमन्त्रालयेन केन्द्रीय सशस्त्र पुलिस बलेषु पूर्व अग्निवीराणां नियुक्तौ महत्पदक्रमः अयं स्वीकृतः वर्तते। वार्ताहरैः सह वार्तालापं कुर्वती सा अवदत् यत् CISF इत्यनेन अपि अस्मिन् विषये सर्वाः व्यवस्थाः कृताः सन्ति। सा अवदत् यत् 10% रिक्तस्थानानि पूर्वाग्निवीराणां कृते आरक्षितानि भविष्यन्ति। उत्तराखण्डे समान नागरिक संहितायाः प्रतिवेदनम् अद्य प्रभृति सर्वजनसामान्याय उपलभ्यते। नियम कार्यान्वयन समितेः अध्यक्षः शत्रुघ्न सिंहः नागरिक संहिता उत्तराखण्डस्य प्रतिवेदनं प्रस्तुतवान्। विमल्डन टेनिस क्रीडायां 7म वरीयता प्राप्ता इटली देशस्य जैस्मिन पाओलिनी महिला एकल क्रीडायाः अन्तिमं चक्रं प्रविष्टा अस्ति इति वार्ताः।